मध्योद्भवे भुवः इळावृतनाम्नि वर्षे गौरीप्रधानवनिताजनमात्रभाजी शर्वेण मन्त्रनुदिभिः समुपास्यमानं सङ्कर्षणात्मकम् अधीश्वर संश्रये त्वाम्। मध्योद्भवे भुव इळावृतनाम्नि वर्षे गौरीप्रधानवनिताजनमात्रभाजी शर्वेण मन्त्रनुदिभिः समुपास्यमानं सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम्। भद्राश्वनामक इळावृतपूर्ववर्षे भद्रश्रवोभिऋषिभिः परिणूयमानं कल्पान्धगूढनिगमोद्धरणप्रवीणं ध्यायामि देव हयशीर्षतनुं भवन्तम्। भद्राश्वनामक इळावृत पूर्ववर्षे भद्रस्रवोभिः ऋषिभिः परिणूयमानं कल्पान्त गूढ निगम उद्धारण प्रवीणं ध्यायामि देव हयशीर्षतनुं भवन्तम्। ध्यायामि दक्षिणगदे हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेघशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तम्। ध्यायामि दक्षिणगदे हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिम् एकशुद्धज्ञानप्रदं नरहरिं भगवन् भवन्तम्। वर्षे प्रदीजिललितात्मनि केतुमाले लीलाविशेषलसितस्मितशोभनाङ्गं लक्ष्म्या प्रजापतिसुतैश्च निसेव्यमाणं तस्या प्रियाय धृतकामतनुं भजे त्वाम्। वर्षे प्रदीजि ललितात्मनि केतुमाले लीलाविशेषलसितस्मितशोभनाङ्गं लक्ष्म्या प्रजापतिसुतैः च निसेव्यमाणं तस्याः प्रियाय धृतकामतनुं भजे त्वाम्। रम्येषु दीजिगलु रम्यगनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणं भक्तैकवत्सलममल्सरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम्। रम्ये हि उदीजि गलु रम्यगनाम्नि वर्षे तद् वर्षनादम् अनुवर्य सपर्यमाणं भक्तैकवत्सलम् अमल्सर हृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम्। वर्षं हिरण्मय समाह्वयमौत्तराः मासीनमद्रिधृति कर्मडकामडाङ्गं संसेवदे पितृगण प्रवरोर्यमायं तं त्वां भजामि भगवन् परचिन्मयात्मन्। वर्षं हिरण्मय समाह्वयं सम आह्वयं
औत्तराहम् आसीनम् अद्रि धृति कर्मड कामडाङ्गम् संसेवदे पितृगण प्रवरः अर्यमा यं तं त्वां भजामि भगवन् पर चिन्मयात्मन् किञ्जोत्तरेषु कुरुषु प्रिययादरण्या संसेविदो महितमन्त्रनुदिप्रभेदै दंष्ट्राग्रघृष्टगणपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञानुदयज्ञवराहमूर्ते किं च उत्तरेषु कुरुषु प्रिययादरण्या संसेविदः महितमन्त्रनुदिप्रभेदैः दंष्ट्रा अग्र घृष्ट गण पृष्ठ गरिष्ठ वर्ष्मा त्वं पाहि विज्ञानुद यज्ञ वराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेविदो हनुमदा दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मक परिलसन् परिपाहि विष्णु यां यां दिशं भजति किं पुरुष आख्यवर्षे संसेविदः हनुमदा दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णु श्रीनारदेन सह भारतगण्डमुख्यैस्त्वं साङ्ख्ययोगनुदिभिः समुपास्यमान आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसगा परिपाहि भूमन् श्रीनारदेन सह भारतगण्डमुख्यैः त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालम् इह साधुजना अभिरक्षी नारायणः नरसकः परिपाहि भूमन् प्लाक्षेर्करूपमयि शाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनिवह्निरूपं क्रौञ्जेम्बुरूपमदवायुमयं च शाके त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोगा प्लाक्षे अर्करूपम् अयि शाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनि वह्निरूपं क्रौञ्जे अम्बुरूपम् अद वायुमयं च शाके त्वां ब्रह्मरूपम् अपि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रगरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वभिकल्प्यमाने त्वं शिंशुमारवपुषा महदामुपास्य सन्ध्यासुरुन्धि नरकं मम सिन्धुशायिन् सर्वैः ध्रुवादिभिः उडुप्रगरैः ग्रहैः च पुच्छादिकेषु अवयवेषु अभिकल्प्यमानैः त्वं शिंशुमारवपुषा महदाम् उपास्यः सन्ध्यासु रुन्धि नरकं मम सिन्धुशायिन् पाताळमूलभुविशेषतनुं भवन्दं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं
भुजगाङ्गनाभिर्जुष्टं भजे हरगदान् गुरुगेहनाथ पादाळमूलभुवि शेषतनुं भवन्तम् लोलैककुण्डलविराजिसहस्रशीर्षम् नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ